ओम वाक्यकारं वररुचिं भाष्यकारं पतंजलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। पाणिनीय व्याकरणस्य पूर्वपाठेषु सामान्यतः प्रत्याहार निर्माणम्, इत्संज्ञा विधायकानि सूत्राणि, वर्णानां भेदाः एवञ्च वर्णानां सावर्ण्यम् इति एते विषयाः आलोचिताः। सर्वाणि इत्संज्ञा विधायकानि सूत्राणि आलोचितानि। लोपः कः भवति इति विषयः अपि समाप्तः। आदिरन्तेन सहेता इति सूत्रेण प्रत्याहार निर्माणम् आलोचितम्। एवञ्च ऊकालो ह्रस्वदीर्घप्लुतः उच्चैरुदात्तः नीचैरनुदात्तः समाहारः स्वरितः इत्यादिभिः सूत्रैः मुखनासिकावचनोनुनासिक इत्यादिभिः सूत्रैः वर्णोच्चारणं वर्णभेदाः इति विषयः गतः। एवञ्च तुल्यास्य प्रयत्नं सवर्णम् इति सूत्रेण सवर्णसंज्ञा का भवति, कुत्र भवति, केषां भवति इति विषयः स्पष्टीकृतः। अग्रे यः पाठः ग्राह्यः वर्तते तत्र सूत्रमस्ति अणुदित् सवर्णस्य चाप् प्रत्ययः, तदर्थं पटलं प्रदर्श्यते। अत्र सूत्रमस्ति अणुदित् सवर्णस्य चाप् प्रत्ययः। सूत्रस्य अर्थं तावत् पश्यामः। तत्र तस्य सर्वप्रथमं तु पदच्छेदः। तर्हि अण् उदित् सवर्णस्य च अप्रत्ययः इति एवं पदच्छेदः वर्तते। कति पदानि सन्ति? अण् उदित् इत्यत्र उ वर्तते। उदित् सवर्णस्य च अप्रत्ययः इति एवं पञ्च पदानि सन्ति। स्वं रूपं शब्दस्या शब्दसंज्ञा इति सूत्रात् स्वम् इति पदम् अनुवर्तते। एवञ्च तस्य परिणामः भवति स्वस्य इति। अस्माभिः इदं पूर्वमालोचितमस्ति। विभक्तिविपरिणामः इति कश्चित् विषयः अस्ति। यानि पदानि अ, तत्र आनीयन्ते सूत्रे न उल्लिखितानि, सूत्रेषु अदृष्टं पदं सूत्रान्तरात् अनुवर्तनीयं भवति, तत् अनुवर्तितं पदं तस्य कदाचित् विभक्तिविपरिणामः वचनविपरिणामः कर्तव्यः भवति। तद्वदत्र स्वम् इति पदस्य स्वस्य इति विपरिणामः कृतः। तदा अण् उदित् सवर्णस्य स्वस्य स्वस्य च अप्रत्ययः इति एवं रूपेण किञ्चित्, तथापि यदि क्रमेण स्थापयामः तर्हि अत्र किं कर्तव्यं भवति? अप्रत्ययः इति अत्र भवति। अप्रत्यय इत्यस्य सम्बन्धः अण् इत्यनेन वर्तते, उदित् इत्यनेन नास्ति। अण् इति प्रथमान्तम्, अप्रत्ययः इति प्रथमान्तम्, उदित् इति प्रथमान्तं, सवर्णस्य षष्ठ्यन्तं, स्वस्य इति षष्ठ्यन्तं, च इति अव्ययम्। तर्हि प्रथमान्तपदानां परस्परम् अन्वयः भवति, परन्तु अत्र प्रथमान्तपदानि त्रीणि। तत्र व्याख्यानबलात् पूर्वाचार्यैः यद् व्याख्यानं कृतमस्ति तद्बलात् इदं ग्राह्यं भवति यत् अण् इत्यस्य अप्रत्ययः इत्यनेन सम्बन्धः अस्ति। अप्रत्ययः इत्यपि विशेषणमस्ति, तस्मात् तत् अप्रत्ययः अण् उदित्, अत्र एकः चकारः योजनीयः, अध्याहारः कर्तव्यः भवति, उदित् च। इतोपि तस्य स्पष्टतायै किं कुर्मः? उदित् इति पूर्वं स्थापयामः, अण् इति परं स्थापयामः। तदा
एवं तद्भवति। उदित् इति एकः अप्रत्ययः अण् च स्वस्य सवर्णस्य च इति आयाति। एवञ्च इदं सूत्रं संज्ञाप्रकरणे पठितं, तस्मात् संज्ञा इति एकं पदम् अध्याहार्यं भवति। संज्ञा तर्हि कः अर्थः आयाति? उदित् अप्रत्ययः अण् च स्वस्य सवर्णस्य स्वस्य च अथवा स्वस्य सवर्णस्य स्वस्य च संज्ञा भवति इति अर्थः आयाति। स एव अर्थः अत्र लिखितः वर्तते। उदित् च अप्रत्ययः अण् च सवर्णस्य स्वस्य च संज्ञा भवति इति अर्थोऽपि लिखितः वर्तते। अधुना अत्र केचित् प्रश्नाः उद्भवन्ति, तेषां किञ्चित् आलोचना करोतु। अत्र अण् इति किम् इति प्रश्नः भवति। वयं जानीमः माहेश्वरसूत्रेषु ऐ ऐ उण् इति सूत्रमस्ति। ततः परं ऋलुक् इति सूत्रमस्ति। ए ओम् इति सूत्रमस्ति। ऐ औच् इति सूत्रमस्ति। ततः परम् अयवरट् इति सूत्रम्। ततः परं लण् इति सूत्रम्। अत्र इदं दृश्यते यत् णकारः स्थानद्वये अस्ति। अत्रापि णकारः, अत्रापि णकारः, स्थानद्वये णकारः। यदि अहम् अण् इति प्रत्याहारं करोमि तर्हि प्रश्नः उदेति, किम् अण् इत्युक्ते अत्र पूर्वणकारेण अकारः अथवा परणकारेण? अयं पूर्वणकारः उच्यते व्याकरणे, अयं परणकारः उच्यते। किम् अण् प्रत्याहारः पूर्वणकारेण अथवा परणकारेण इति प्रश्नः उदेति। तत्र सामान्यतः व्याकरणशास्त्रे यत्र कुत्रापि अण् अस्ति चेत् ऐ ऐ उण् इत्यत्र यः णकारः वर्तते तेनैव प्रत्याहारः ग्राह्यः। सर्वत्र अण् इति पूर्वणकारेण। तथैव प्रश्नः उदेति, यदि क्वचित् इण् इति प्रत्याहारः अस्ति तर्हि सः सामान्य अत्र नकारेण प्रत्याहारद्वयमेव आवश्यकं भवति। उण् इति प्रत्याहारस्य आवश्यकता नास्ति। अण् इति प्रत्याहारः वर्तते, इण् इति प्रत्याहारः वर्तते। यदा अण् इति प्रत्याहारः भवति तर्हि पूर्वणकारेण, इण् प्रत्याहारः भवति तदा सर्वदैव परणकारेण इति सामान्य व्यवस्था वर्तते। तर्हि अत्र इदम् उच्यते पूर्वणकारेण सह, इदं परणकारेण सह इति एवं। परन्तु इदं यत् प्रकृतं सूत्रमस्ति, आलोचनायां सम्प्रति यत् सूत्रं गृहीतमस्ति, तत्र अण् परणकारेण ग्राह्यः इति किञ्चित् भेदः वर्तते। यत् सर्वत्र पाणिनीयव्याकरणे अण् इति प्रत्याहारः पूर्वणकारेण भवति, परन्तु अणुदित् सवर्णस्य चा प्रत्ययः इति इदं यत् सूत्रं तत्र पूर्वणकारेण न ग्राह्यः, परणकारेण ग्राह्यः। तद्विषये एका कारिका, कारिका इति श्लोकः इति उच्यते, कारिका अथवा श्लोकः वर्तते। सः एवं परेणैवेन ग्रहाः सर्वे, पूर्वेणैवे परेणैवेन ग्रहाः सर्वे पूर्वेणैवान् ग्रहामताः। ऋतेणुदित् सवर्णस्य इत्येतदेकं परेण तु। किमस्ति इदम्? परेण इन् ग्रहाः सर्वे। तर्हि इण् इन् ग्रहाः इति इण् इति प्रत्याहाराः गृह्यन्ते ते परेण, परेण इन् ग्रहाः सर्वे पूर्वेण एव अण् ग्रहाः मताः। तर्हि यदि अण् प्रत्ययः भवति सः पूर्वेण ग्राह्यः इति अर्थः आयते। पूर्वेणैवान् अण् इति प्रत्याहारः सर्वत्र एवं। परन्तु ऋते अर्थात् इदं स्थानं त्यक्त्वा, इदं स्थानम् अपवादभूतम्,
किं तत् ऋते अणुदित सवर्णस्य, अर्थात अस्माकम् इदं प्रकृतं सूत्रं ऋतेनुदित सवर्णस्य इति एतदेकम् एतद् एकं परेण तु इति अत्र लिखितमस्ति ऋते अणुदित सवर्णस्य इति एतदेकं परेण तु, अर्थात अणुदित सवर्णस्य च प्रत्ययः इति सूत्रे तु अ, इदं यदस्ति अण् प्रत्याहारः वर्तते सः परणकारेण ग्राह्यः। तर्हि अण् सम्प्रति अण् इति प्रत्याहारे के वर्णाः इति चेत् अ इ उ ऋ लृ ए ओ ऐ औ अयवर ल इति एते वर्णाः सन्ति इति समायातम्। तर्हि सूत्रे यानि पदानि सन्ति तेषाम् अर्थः अत्र निर्धार्यः भवति। तस्मात् अण् इत्यस्य अर्थः अस्माभिः अत्र दृष्टः। अण् इति प्रत्याहारे अ इ उ, अर्थात् माहेश्वर सूत्रे उल्लिखिताः ये वर्णाः ते अत्र अण् प्रत्याहारे संज्ञिनः सन्ति। अण् इति संज्ञा प्रत्याहारः वर्तते। अयु ऋलु एवो अयौ हयवरल इति एते संज्ञिनः सन्ति इति आगतम्। तर्हि सूत्रे यद् यद् अस्ति किं तत् अण् उदित, अण् उदित इत्यस्य अर्थः द्रष्टव्यः भवति। सर्वेषां द्रष्टव्यमस्ति। अधुना उदित इत्यस्य अर्थः द्रष्टव्यः। उदित इत्यत्र उ इति वर्तते। उद् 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 इत यस्य सः उदित इति एवम् अत्र बोद्धव्यम्। तर्हि अत्र उद् इति किमस्ति? उ इति वर्णबोधनाय पाणिनिमुनिः एकं तकारं योजयति। तेन केवलम् उ वर्णः बोध्यते, उकारः बोद्धव्यः इति अर्थः वर्तते। अत्र इदं तपरकरणम् इति उच्यते। तपरकरणम् अग्रे सूत्रमागमिष्यति तपरकरणम्। परन्तु अत्र यः तः तपरः तपरकरणमिति तः परः क्रियते, उकारात् परं तकारः स्थापितः। किमर्थम् इति चेत् किं प्रयोजनम् इति चेत् अत्र उच्चारणसौकर्यं प्रयोजनम्। उद् इति एकं। द्वितीयं तु अत्र तस्य उपरि एवं चिह्नमपि दृश्यते। तर्हि कः अर्थः? सः अनुनासिकः वर्तते। तर्हि अत्र यः तकारः उच्चारणसौकर्याय उकारः वर्तते तदुपरि अनुनासिकचिह्नं, तर्हि तस्य कः अर्थः भवति? यत्र अनुनासिकः अच् दृश्यते तस्य किं भवति? वै अस्माभिः इत्संज्ञा विधायकानि सूत्राणि पठितानि। तत्र किमस्ति? उपदेशे अच् अनुनासिकः इत्, उपदेशे जनुनासिक इति किमपि सूत्रम् अस्माभिः पूर्वम् आलोचितमस्ति। तर्हि इदं सूत्रं वर्तते अणुदित सवर्णस्य च प्रत्यय इति सूत्रमस्ति। तत्र उदित इति गृहीतमस्ति। तर्हि अयम् इत्संज्ञकः वर्तते। परन्तु अत्र इत्संज्ञा भवति इति न, अन्यत्र यस्य अत्र उदित इति पदे किमस्ति? उद् इत् यस्य इति अस्माभिः अर्थः कृतः। अर्थात् उकारः इत् यस्य भवति सः उदित कस्य भवति भोः? तर्हि पाणिनिमुनिना उ चु टु टु उ इति व्यवहारः कृतः वर्तते। अत्र क इत्यत्र ऊकारः, चु च इत्यत्र चु इत्यस्मिन् उकारः इति सर्वत्र एतेषु यः उ वर्तते सः अनुनासिकः वर्तते। एवञ्च उपदेशे जनुनासिक इति सूत्रेण तस्य वित्संज्ञा भवति। कु इत्यस्य कः अर्थः? पूर्वम् अस्माभिः सह आलोचितः वर्तते। कु इत्यनेन कु इत्यस्य कः अर्थः चेत् क वर्गः, चु इत्यस्य च वर्गः, टु इत्यस्य ट वर्गः, तु इत्यस्य त वर्गः, पु इत्यस्य प वर्गः इति एवं वर्गीयव्यञ्जनानि कुचु टु तु पु इति एतेन वर्गीयव्यञ्जनानि स्पर्शवर्णाः गृह्यन्ते। तर्हि उदित उकारः इत्यस्य एतेषाम् अस्ति। तर्हि वर्गीयव्यञ्जनानि उदित इत्यनेन किम् आयाति इति चेत् वर्गीय व्यञ्जनानि
अथवा यै इति प्रत्याहारः यः वर्तते तत्र ये वर्णाः भवन्ति ते सर्वेपि, अथवा स्पर्शवर्णाः इति विविधैः प्रकारैः इदम् इदं वक्तुं शक्यते। स्पर्शवर्णाः, उदित् इत्यनेन स्पर्शवर्णाः ग्राह्याः। तर्हि अण् उदित् इति द्वयोः पदयोः अर्थः अस्माभिः आलोचितः। सूत्रे यानि पदानि सन्ति प्रत्येकं पदानां अर्थविवरणम् आवश्यकं भवति। तर्हि अण् इत्यस्य अर्थः गतः, उदित् इत्यस्य अर्थः गतः। अधुना अस्माभिः द्रष्टव्यम् अस्ति अप्रत्ययः इत्यस्य कः अर्थः। तर्हि प्रत्ययः इत्यस्य कः अर्थः भोः इति अ, म- पाणिनिमुनेः अष्टाध्याय्यां तृतीयाध्यायः यः वर्तते, तृतीयाध्यायस्य प्रथमं सूत्रं, तृतीये प्रथमं सूत्रं, ततः आरभ्य पंचमाध्याय पंचमस्य पंचमे अन्तिमं सूत्रं यद् वर्तते तत्र इदं प्रथमं सूत्रं किमस्ति? प्रत्ययः। एवञ्च इदम् अधिकारसूत्रं वर्तते। कियद्दूरम् अयम् अधिकारः गच्छति? तर्हि पंचमाध्यायस्य अन्तिमं सूत्रं यावत् गच्छति। तर्हि तृतीयाध्याये, चतुर्थाध्याये, पंचमाध्याये सर्वत्र यस्य यस्य विधानं भवति, येषु त्रिषु अध्यायेषु यस्य यस्य विधानं भवति तस्य तस्य नाम प्रत्ययः इति पारिभाषिकः अर्थः व्याकरणे सर्वत्र गृह्यते। प्रत्ययपदस्य अयमेव अर्थः, पारिभाषिकः अर्थः, परिनिष्ठितः अर्थः स एव व्याकरणशास्त्रे सर्वत्र ग्राह्यः भवति, पाणिनीयतन्त्रे। परन्तु अ, अत्र अस्मिन् सूत्रे प्रत्ययपदस्य अयम् अर्थः न गृह्यते। अर्थात् प्रत्ययपदस्य स एव अर्थः गृहीतः चेत् अप्रत्ययः इत्यस्य अर्थः एतेषु अध्यायेषु यत् न विहितं तत् अप्रत्ययः इति अर्थः आगच्छेत्, परन्तु तथा अत्र अभिप्रेतं नास्ति। तर्हि प्रत्ययपदस्य कः अर्थः? तर्हि प्रतीयते, विधीयते इति प्रत्ययः। कः अर्थः अभिप्रेतः? विधीयते अर्थात यस्य विधानं भवति सः प्रत्ययः इति अपरः अर्थः अत्र अस्मिन् सूत्रे कर्तव्यः भवति। यः पारिभाषिकः अर्थः तृतीय चतुर्थ पंचमाध्याये यद् विहितं तत् प्रत्ययः इति यः अर्थः सः अस्मिन् सूत्रे न गृह्यते। अत्र भिन्नः अर्थः ग्राह्यः। कः सः इति चेत् प्रतीयते, विधीयते इति प्रत्ययः। किम् अत्र अभिप्रेतमस्ति? अष्टाध्याय्यां यद् यद् विधीयते तत् तत् प्रत्ययः इति सामान्यतः वक्तव्यम् एतत् सूत्र परिधौ। अष्टाध्याय्यां यद् यद् विधीयते, विधीयते इत्यस्य अर्थः कः? तर्हि अ, वयम् एकं सूत्रं पश्यामः। इको यणचि इति एकं सूत्रमस्ति। अस्य अर्थः भवति इकः स्थाने यण् भवति अचि परतः इति एवं सामान्यतः क्रियते संहितायां विषये भवतु। तर्हि यदि क्वचित् अच् अस्ति ततः पूर्वम् अव्यवहितपूर्वम् इक् अस्ति, तर्हि अस्य अपसारणं कृत्वा तत्र यण् स्थाप्यते, यद् यद् यन् आनीय स्थाप्यते। तर्हि एकम् उदाहरणं पश्यामः। यथा सुधी उपास्यः इति एकं स्थलमस्ति। अत्र सुध इत्यत्र ततः परम् ईकारः वर्तते, ततः परम् उ वर्तते, ततः परम् उपास्य। अत्र किमस्ति? अयं यः उ वर्तते सः अच् अस्ति, अयं यः इक् अस्ति सः इकारः अस्ति, सः इक् अस्ति इति सामान्यतः गृह्णीमः चेत् अचः अव्यवहितपूर्वम् इक् अस्ति, तस्मात् इकारस्य स्थाने यन् क्रियते। वयमिदं तथा कुर्मः। शुद्ध य उपास्यः इति भवति, अग्रे गत्वा तस्य शुद्ध्यु शुद्धयु यु उकारः युज्यते, शुद्ध्युपास्यः इत्येवं भवति। तर्हि अतः किं कृतं?
यत् इकारस्य अपसारणं कृत्वा तस्य स्थाने यकारः आनीय स्थापितः। पूर्वं किं किम् आसीत्? सूत्रे त्रीणि पदानि सन्ति। इक्, यण्, अचि इति एवं रूपेण त्रयः प्रत्याहाराः सन्ति। उदाहरणे किं दृश्यते? पूर्वतः अच् अस्ति, ततः पूर्वं पूर्वतः एव इक् अस्ति। एवम् अस्ति चेत् इक् अयं यः इकारः तस्य अपसारणं भवति, नूतनतया अत्र यकारः आनीय स्थाप्यते। तर्हि यः नूतनतया आनीय स्थाप्यते सः विधीयते इति अर्थः कर्तव्यः। एवञ्च यः पूर्वतः वर्तते सः न विधीयते, स तु पूर्वतः एव वर्तते। तर्हि अत्र विधीयते इत्यस्य विधीयमानः अर्थात् यः विधीयते सः विधीयमानः इति अर्थः कर्तव्यः। यः विधीयते सः विधीयमानः। तर्हि अस्मिन् सूत्रे यण् विधीयमानः वर्तते। तर्हि अन्यौ द्वौ कीदृशौ स्तः? तर्हि अविधीयमानौ। तर्हि यः विधीयते सः विधीयमानः, न यः न विधीयते न विधीयमानः अविधीयमानः इति अर्थः भवति। न विधीयमानः अविधीयमानः अर्थात् यस्य विधानं न भवति, पूर्वतः अस्ति इति। अन्यथा पूर्वतः अपि नास्ति, अधुनापि न विधीयते, सोऽपि अविधीयमानः एव, परन्तु तेन अस्माकं न किमपि कार्यं सिद्ध्यति। तस्मात् अत्र अविधीयमानः इत्यनेन किं ग्राह्यम् इति चेत् यः पूर्वतः वर्तते परन्तु नूतनतया आनीय न स्थाप्यते, विधीयमानः नास्ति, सः अविधीयमानः। तर्हि इको यणचि इति सूत्रे इक् अविधीयमानः वर्तते, अच् अविधीयमानः वर्तते, यण् विधीयमानः वर्तते। अत्र यः अविधीयमानः स एव अप्रत्ययः। किम् अस्माभिः अत्र किं कृतं? प्रतीयते विधीयते इति प्रत्ययः, अर्थात् विधीयमानः प्रत्ययः। अत्र अस्मिन् सूत्रे प्रत्ययः इत्यस्य कः अर्थः ग्राह्यः इति चेत् विधीयमानः, अर्थात् अष्टाध्याय्यां यत्र यत्किमपि विधीयते तत्सर्वमपि प्रत्ययः इति। परन्तु अत्र तु प्रत्ययः इति पदं न प्रयुक्तम्, अप्रत्ययः इति प्रयुक्तं। तर्हि अप्रत्ययः इत्यस्य कः अर्थः? अविधीयमानः। तर्हि अष्टाध्याय्यां यः यः अविधीयमानः सः सः अत्र अप्रत्ययः इति आगतं। तर्हि अप्रत्ययः इत्यस्य अर्थः अत्र अधुना अस्माभिः दृष्टः। तर्हि अत्र सूत्रे किमस्ति? अण् अप्रत्ययः अण् इति अस्ति किल? अप्रत्ययः अण् एवञ्च उदित् एवं। तर्हि त्रयाणामपि अर्थविवरणं जातम् एतावत्। अप्रत्ययः अण् उदित्। तर्हि यदि क्वचिदपि तथा अण् दृश्यते, यः अविधीयमानः अस्ति, यदि क्वचिदपि तथा अण् दृश्यते आगतः यः अविधीयमानः अस्ति, उदित् उदीयमानः अस्तु अविधीयमानः अस्तु तद्विषये चिन्ता नास्ति। अविधीयमानः इति विशेषणं केवलम् अण् इत्यस्य एव वर्तते, उदित् इत्यत्र तत् नावश्यकं। तस्मात् सौकर्यार्थं किं करोमि? उदित् पूर्वं स्थापयामि, अप्रत्ययः अण् इति परं स्थापयामि। तेन अप्रत्ययः इति अण् इत्यस्यैव विशेषणम् इति किञ्चित् पठनेन स्पष्टं भवति। तर्हि उदित् अप्रत्ययः अण् सवर्णस्य स्वस्य च संज्ञा भवति। एवं तर्हि यदि क्वचित् अप्रत्ययः अण् अस्ति, सः स्वस्यापि संज्ञा भवति, स्वसवर्णस्यापि संज्ञा भवति। सवर्णसंज्ञा इतः पूर्वं पूर्वसूत्रेण कृता अस्ति। तस्मात् तस्य अत्र अर्थः भवेत्। एकम् उदाहरणं गृह्यते चेत् स्पष्टं भवेत्। अत्र किमस्ति? क्वचिदपि उदाहरणे यदि अण् आगतः, तर्हि एवञ्च सः यदि अविधीयमानः अस्ति, तर्हि सः किं करोति? एकः आगतः वर्णः स्वस्य सवर्णानां बोधकः भवति, संज्ञा भवति। तर्हि स्वसवर्णान् गृह्णाति। तस्मात् अत्र एकं वाक्यमस्ति, गृह्णन्ति अकारादयः स्वसवर्णान् येन तद्ग्रहणकम्। अर्थात् इदं सूत्रं यद् अस्ति तद् ग्रहणकशास्त्रम् इति व्याकरणे प्रसिद्धम्।
इदं सूत्रं ग्रहणकशास्त्रम् अतः ग्रहणकसूत्रं ग्रहणकशास्त्रमेव उच्यते। किमिदं ग्रहणकशास्त्रम् इति चेत् अत्र अप्रत्ययः अण् स्वसवर्णान् गृह्णाति अनेन सूत्रेण, एतत् सूत्रबलादेव। अत्र इदं यत् अस्माभिः सूत्रं गृहीतमासीत् तद्विषये किञ्चित् आलोचना इतोपि कर्तव्या भवति, तेन इदम् इतोपि स्पष्टं भवेत्। अत्र सूत्रमस्ति इको यणचि, इकः स्थाने यण् स्याद् अचि परतः इति अस्य अर्थः अस्ति भवतु। अत्र अच् अच् वर्तते, इक् वर्तते, यण् वर्तते, अच् इति प्रत्याहारः वर्तते। अधुना यदि क्वचित् इक् अस्ति, स च इक् यदि अचः अव्यवहित पूर्वम् अस्ति, तर्हि इकः स्थाने यण् कर्तव्यः इति सूत्रस्य अर्थः वर्तते। तर्हि इक् इति प्रत्याहारे के वर्णाः इति चेत्, इक् इत्यत्र वयम् इदं जानीमः इ उण् एवञ्च ऋ लृक् इति एवं सूत्रद्वयम् अत्र माहेश्वरसूत्रद्वयं लिखितम्। तर्हि इक् इत्यत्र कथं प्रत्याहारः कृतः, अयम् इकारः गृहीतः, अयं ककारः गृहीतः, इक् इति प्रत्याहारः उत्पन्नः निर्मितः। तर्हि इक् इति प्रत्याहारे के वर्णाः, इ उ ऋ लृ इति एते चत्वारः एव वर्णाः। अत्र इदम् अस्ति किम्, अत्र इदं दृश्यते यत् इक् प्रत्याहारे दीर्घः ईकारः नास्ति, दीर्घः ऊकारः नास्ति। इदम् अस्माभिः पूर्वमपि आलोचितमस्ति। तर्हि इक् इति प्रत्याहारे दीर्घः इकारः नास्ति। एवञ्च पाणिनिमुनिना प्रत्याहारः निर्मितः। तर्हि प्रत्याहारे केषां ग्रहणं चेत् उच्चारितानामेव ग्रहणम्। अर्थात इक् इति प्रत्याहारे यत्र कुत्रापि अण् प्रत्याहारः भवतु, हल् प्रत्याहारः, अल् प्रत्याहारः, अच् प्रत्याहारः, यः कोऽपि प्रत्याहारः भवतु, सर्वत्र उच्चारितस्यैव ग्रहणं कर्तव्यम्। अकारणं तत्र कारणमेव नास्ति, अथवा तत्र कापि युक्तिः नास्ति यया अनुच्चारितानां ग्रहणं भवेत्। अन्यथा अनुच्चारितानां यस्य कस्यापि ग्रहणं भवेत्। तर्हि अत्र के उच्चारिताः इति चेत् अ इ उ ऋ लृ इति एते उच्चारिताः सन्ति। तस्मात् इक् इति प्रत्याहारे अ, केषां ग्रहणम् इति चेत् माहेश्वरसूत्रेषु उल्लिखिताः साक्षात् उच्चारिताः तेषाम् एव ग्रहणम्। तेन इक् इति प्रत्याहारे दीर्घः ईकारः नास्ति। यदि दीर्घः इकारः नास्ति तर्हि इकः स्थाने यण् स्याद् अचि अचि परे इति अर्थः कृतः चेत् इकः स्थाने, तर्हि ह्रस्वस्य इकारस्य, ह्रस्वस्य उकारस्य, ह्रस्वस्य ऋकारस्य स्थाने यण् भवेत्, दीर्घस्य तु न भवेत्। तत्र इदम् उदाहरणं यदि स्वीकुर्मः, सुधी उपास्यः, अत्र यदि वयम् इक् इति प्रत्याहारं पश्यामः तर्हि अयम् इकार दीर्घः इकारः इक् इति प्रत्याहारे नास्ति एव। तस्मात् वयम् इदं न वक्तुं शक्नुमः अयम् इक् अस्ति इति। उकारः अच् अस्ति, सरस्वः वर्तते, तत्र समस्या नास्ति। परन्तु इक् अयम् ईकारस्तु इक् प्रत्याहारे न लभ्यते। तस्मात् इक् इत्यस्य इत्यनेन अस्य बोधः न भवति चेत् इको यणचि इति सूत्रस्य अत्र प्रवृत्तिः न भवेत्, यतोहि अयम् ईकारः इक् प्रत्याहारे नास्ति। परन्तु प्रवृत्तिस्तु कार्या वर्तते। अत्र इकः इको यणचि इति सूत्रस्य प्रवृत्तिः कर्तव्या। तर्हि यत् प्रथमं प्रत्याहारनिर्माणसूत्रं वर्तते तद्वशात् केवलं ह्रस्वानामेव बोधकः भवति अयं प्रत्याहारः, दीर्घानां तु न भवति। दीर्घानामपि बोधकः भवतु इति यदि इच्छा स्यात् तर्हि पुनः वचनम् आवश्यकं। वचनं विना स्वतः ग्रहणं न करिष्यति। तदर्थं पाणिनिमुनिना अत्र वचनमेव कृतं। यदि क्वचित् अण् अस्ति, सः यदि अविधीयमानः अस्ति तर्हि सः स्वस्य एवञ्च स्व स
सवर्णानां संज्ञा भवति इति खलु। यदि क्वचित् अण् अस्ति सः अविधीयमानः अस्ति चेत् सः स्वस्य संज्ञा भवति, एवञ्च स्ववर्णानां च संज्ञा भवति। तदा किं भवेत्, अत्र यथा अयं यः ईकारः वर्तते, वस्तुतः अयं यः सूत्रे उल्लिखितः इक् अस्ति, इकः स्थाने यण्, तर्हि यदि क्वचित् इक् अस्ति, सः यदि अचः पूर्वम् अस्ति, तर्हि अत्र अस्माभिः आलोचितमस्ति इक् अच् च पूर्वतः विद्येते। इक् अच् च पूर्वतः विद्यते, नूतनतया यण् स्थाप्यते, आनीयते, विधीयते। तर्हि यण् विधीयमानः वर्तते, इक् अच् च अभिधीयमानः अस्ति। तस्मात् इक् यदि अविधीयमानः अस्ति तर्हि सः इक् किं कुर्यात्, तर्हि इक् इत्यत्र इक् इक् अण् मध्ये वर्तते किल, अण् मध्ये अ इ उ ऋ ए ओ परेण णकारेण वर्तते। तस्मात् इक् इति प्रत्याहारः अपि अण् प्रत्याहारमध्ये पाति वर्तते। तस्मात् अयम् इक् अपि अण् एव अस्ति, सामान्यतः अण् मध्यस्थः एव। तेन अयम् इक् किं कुर्यात्, स्वसवर्णानां संज्ञकः स्यात्। यदि अयं स्वसवर्णानां संज्ञकः, स्वस्य स्वसवर्णानां च, तर्हि एकः ह्रस्वः इका, अत्र एक इक् अस्ति, तर्हि अत्र इ स्वस्य सवर्णानाम् इति 18 भेदाः सन्ति, तेषां संज्ञकः स्यात् इति। एवं रूपेण इ अ इ उ ऋ इति 18 संज्ञा स्यात्। लु वर्तते सः लु ए ओ ऐ औ इति एते 12 संज्ञा। अत्र लकारस्य दीर्घः नास्ति, तस्मात् ह्रस्वः प्लुतः इति एव वर्तते। एवञ्च ए ओ ऐ औ इति प्रत्येकम् 18 भेदाः सन्ति। एकारस्य ह्रस्वाभावात्, ओकारस्य ह्रस्वाभावात्, ऐकारस्य ह्रस्वाभावात्, औकारस्य ह्रस्वाभावात् इति अत्र बोद्धुं शक्यते। एवञ्च य व ल इति त्रयाणामपि य व ल इति अनुनासिकभेदाः सन्ति। तस्मात् एते यवलाः अपि यवलानां संज्ञा भवन्ति। तस्मात् एकः यकारः द्वयोः संज्ञा, वकारः द्वयोः संज्ञा, लकारः द्वयोः संज्ञा इति। एवं रूपेण एते स्वसवर्णानां बोधकाः भवन्ति, संज्ञा भवन्ति। इदमस्ति ग्रहणकशास्त्रम्। तर्हि अयम् अत्र विषयः वर्तते यत् यदि क्वचित् अविधीयमानः अण् अस्ति, एवञ्च उदित् अस्ति, उदित् इत्यत्र सः विधीयमानः अस्तु अविधीयमानः अस्तु इति चिन्ता कर्तव्या नास्ति। तस्मात् सः तथाविधः अण् एवञ्च उदित् स्वस्य स्वसवर्णस्य च संज्ञा भवति इति अस्य सूत्रस्य समुदितः अर्थः वर्तते। एवम् कश्चित् विषयः नावगतश्चेत् अत्र प्रश्नः कर्तुं शक्यते। किमपि अवशिष्टं वा, सर्वम् आलोचितमेव वर्तते। संज्ञा संज्ञिनः इदम् अत्र एकः मुख्यः विषयः मनसि निधेयः, पूर्व उक्तः एव वर्तते। यदा प्रत्याहारः भवति तदा यः कोऽपि प्रत्याहारः भवतु, तत्र उच्चारितानामेव सः बोधकः भवति। इ उ ऋ लृ इति उच्चारितानामेव बोधकः भवेत्। सामान्यतः तत्र कस्य सूत्रस्य बलात् किं भवेत्, तर्हि यदि वयम् अत्र आदिरन्तेन सहेता इति सूत्रबलात् पश्यामः चेत् अयम् अर्थः भविष्यति। यदि यदि वयम् आदिरन्तेन सहेता इति सूत्रं पश्यामः, तर्हि तेन एतत् सूत्रदृष्ट्या इक् इत्यस्य अर्थः इ उ ऋ लृ, परन्तु
अणुदित् सवर्णस्य चा प्रत्ययः इति सूत्रबलात् इक् इत्यत्र के वर्णः इति चेत् इकारस्य अष्टादश भेदाः, उकारस्य अष्टादश भेदाः सर्वेपि गृहीताः भवन्ति। तस्मात् केन सूत्रबलेन आलोचना क्रियते इति द्रष्टव्यम्। आदिरन्तेन सहेता इति सूत्रबलात् प्रत्याहारः जायते, एवञ्च तत्र उच्चारितानां बोधकः भवति। अणुदित् सवर्णस्य चा प्रत्यय इति सूत्रालोचनया एतत् सूत्रबलात् अविधीयमानः अण् अस्ति चेत् सः स्वस्य स्वसवर्णानां च बोधकः भवति, संज्ञा भवति। तस्मात् यः एकः इकारः भवति स अष्टादशानां बोधकः भवेत्, उकारः अष्टादशानां बोधकः अथवा संज्ञा भवेत् इति अत्र किञ्चित् भेदः वर्तते, अयं मनसि निधेयो भवति। एवं तर्हि तावदेव। तर्हि अद्यतनः पाठः अत्र समाप्तुं शक्यः। ओम्।